ॐ श्रीमात्रे नमः। ॐ नमः शिवाय। श्री अन्नपूर्णाष्टोत्तरशतनामावलिः। ॐ अन्नपूर्णायै नमः। ॐ शिवाय नमः। ॐ देव्यै नमः। ॐ भीमायै नमः। ॐ पुष्ट्यै नमः। ॐ सरस्वत्यै नमः। ॐ सर्वज्ञायै नमः। ॐ पार्वत्यै नमः। ॐ दुर्गायै नमः। ॐ शर्वाण्यै नमः। ॐ शिववल्लभायै नमः। ॐ वेदवेद्यायै नमः। ॐ महाविद्यायै नमः। ॐ विद्यादात्रै नमः। ॐ विशारदायै नमः। ॐ कुमार्यै नमः। ॐ त्रिपुरायै नमः। ॐ बालायै नमः। ॐ लक्ष्म्यै नमः। ॐ श्रियायै नमः। ॐ भयहारिण्यै नमः। ॐ भवान्यै नमः। ॐ विष्णुजनन्यै नमः। ॐ ब्रह्मादिजनन्यै नमः। ॐ गणेशजनन्यै नमः। ॐ शक्त्यै नमः। ॐ कुमारजनन्यै नमः। ॐ शुभायै नमः। ॐ भोगप्रदायै नमः। ॐ भगवत्यै नमः। ॐ भक्ताभीष्टप्रदायिन्यै नमः। ॐ भवरोगहरायै नमः। ॐ भव्यायै नमः। ॐ शुभ्रायै नमः। ॐ परममङ्गलायै नमः। ॐ भवान्यै नमः। ॐ चञ्चलायै नमः। ॐ गौर्यै नमः। ॐ चारुचन्द्रकलाधारायै नमः। ॐ विशालाक्ष्यै नमः। ॐ विश्वमात्रे नमः। ॐ विश्ववन्द्यायै नमः। ॐ विलासिन्यै नमः। ॐ आर्यायै नमः। ॐ कल्याणनिलयायै नमः। ॐ रुद्राण्यै नमः। ॐ कमलासनायै नमः। ॐ शुभप्रदायै नमः। ॐ शुभायै नमः। ॐ अनन्तायै नमः। ॐ वृत्तपीनपयोधरायै नमः। ॐ अम्बायै नमः। ॐ संवारमदन्यै नमः। ॐ मृडान्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ विष्णुसंसेवितायै नमः। ॐ सिद्धायै नमः। ॐ ब्रह्मण्यै नमः। ॐ सुरसेवितायै नमः। ॐ परमानन्ददायै नमः। ॐ शान्त्यै नमः। ॐ परमानन्दरूपिण्यै नमः। ॐ परमानन्दजनन्यै नमः। ॐ परायै नमः। ॐ आनन्दप्रदायिन्यै नमः। ॐ परोपकारनिरतायै नमः। ॐ परमायै नमः। ॐ भक्तवत्सलायै नमः। ॐ पूर्णचन्द्र भवद चन्द्राभवदनायै नमः। ॐ पूर्णचन्द्रनिभांशुकायै नमः। ॐ शुभलक्षणसम्पन्नायै नमः। ॐ शुभानन्दगुणार्णवायै नमः। ॐ शुभसौभाग्यनिलयाय नमः। ॐ शुभदायै नमः। ॐ रतिप्रियायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डमदन्यै नमः। ॐ चण्डदर्पनिवारण्यै नमः। ॐ मार्ताण्डनयनायै नमः। ॐ साध्व्यै नमः। ॐ चन्द्राग्निनयनायै नमः। ॐ सत्यै नमः। ॐ पुण्डरीकहरायै नमः। ॐ पूर्णायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ मायातीतायै नमः। ॐ श्रेष्ठमायायै नमः। ॐ श्रेष्ठधर्मात्मवन्दितायै नमः। ॐ अस्पृष्ट्यै नमः। ॐ सङ्गरहितायै नमः। ॐ सृष्टिहेतवे नमः। ॐ कपर्दिन्यै नमः। ॐ वृषारूढायै नमः। ॐ शूलहस्तायै नमः। ॐ स्थितिसंवारकारिण्यै नमः। ॐ मन्दस्मितायै नमः। ॐ स्कन्दमात्रे नमः। ॐ शुद्धचित्तायै नमः। ॐ मुनिस्तुतायै नमः। ॐ भगवत्यै नमः। ॐ दक्षायै नमः। ॐ दक्षाध्वरविनाशिन्यै नमः। ॐ सर्वार्थसदात्रै नमः। ॐ सावित्र्यै नमः। ॐ सदाशिवकुटुम्बिन्यै नमः। ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः। ॐ सच्चिदानन्दलक्षणायै नमः। इति श्री अन्नपूर्णादेवी अष्टोत्तरशतनामावली सम्पूर्णम्। हर हर महादेव शम्भो शङ्कर। ॐ नमः शिवाय। ॐ श्रीमात्रे नमः। लोका समस्ता सुखिनो भवन्तु। सर्वे जना सुखिनो भवन्तु। समस्तं सन्मङ्गलानि भवन्तु। ॐ शान्ति शान्ति शान्ति।